गीता अदनवमोऽध्यायः राजविद्या राजगुञ्जयोगः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यसूयवे ज्ञानं विज्ञानसहितं यज्ञार्थमोक्षसे सुभागराजगं ते गुह्यतमं प्रवक्ष्याम्यसूयवे ज्ञानं विज्ञानसहितं यज्ञार्थमोक्षसे सुभागराजविद्या राजगुह्यं पवित्रमिदमुत्तमं सर्वेक्षार्वगमनम्यं सुखं कर्तुमव्ययम् अश्रद्धदाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते ऋतुसंसारवत्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः नमस्तानि भूतानि पश्य मे योगमैश्वरं भूतभुन्न च भूतस्थो महात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र भौमः तथा सर्वाणि भूतानि मत्स्थानि पधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिर्वामवस्थभ्य विसृजामि पुनः पुनः भूतग्रामे कृष्णम् असम्प्रकृतेर्वशात् सजमां तानि कर्माणि विबध्यन्ति धनञ्जया उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरं तेजुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोहासामोहकर्माणो मोहज्ञानाविचेतसः सप्तसीमासुरीचैव प्रकृतिमोहिताः आत्मनस्तु मा पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहं धीरहं कृतं पिताहमस्य जगतो माता दाता पितामहः वैद्यं पवित्रमोङ्कारः वृक्षामयुरेव च गणिभट्टा प्रभुस्साक्षी निवासचरणं सुहृत् प्रभवप्रलयस्थानं निदानं बीजमव्ययं तवाम्यहमहं वचनं विगृह्णामि मृषाः च अमृतं चैव मृत्युं च सदसच्चाहमर्जुना त्रैविद्या मां सोमपाः भूतपापाः विघ्ने विश्वा सत्यकिंत्रात्रयन्ते ये पुण्यमासाव्य सुरेन्द्रलोकं अश्नन्ति विद्यां विधिदेवभोगान् वेदं भुक्त्वा स्वर्गलोकं विचारं क्षीणे पुण्ये मध्यलोकं विशन्ति एवं त्रयीधर्ममन्त्रगमनाः तथा कथं कामकामालभन्ते अनन्यां चिन्तयन्तो मां ये जनाः परिपालते तेषां विद्यावियुक्तानां योगेमं वहाम्यहं देवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् आमीतदैज्ञानां भोक्ता प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातस्य वन्दिते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्य यान्ति मज्जाजिनोऽपि माम् अत्रं पुष्पं फलं तोयं यो मे भक्ता प्रयच्छति तदहं पश्मि प्रवृत्तम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभकलयदेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अभिचेषु दुराचारो वदते मामनन्यभाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा स्वशस्त्रान्तं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य एति स्विपापयोनयः स्त्रियो वैश्यास्तथा शूद्राः देवी यान्ति परां गतिं किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजक्षयस्तदा अनित्यमसुखं लोकम् इमं प्राप्य भजस्य मां मन्मनः मध्यस्थो मध्यार्थी मां नमस्कुरु
मामे वैश्यसि युक्त्वैवम् आत्मानं नमत्परायण मन्मनाभव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायण ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे